शिवपञ्चाक्षरस्तोत्रं नागेन्द्रहाराय त्रिलोचनाय भष्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाय महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकराय नमः शिवाय गौरीवदनाम्बजवृन्द सूर्याय दक्षाधुरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमाय मुनीन्द्रदेवार्जितशेखराय चन्द्राकवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय यकाराय नम शिवाय पंचाक्षर पुण्य च पठे शिव सन्निध शिवलोकवापनोति शिवेन सह मोदते इतिशिवचाक्षरस्त्र संपूर्ण